हरि ओं प्रियाः छात्राः, संस्कृतवर्गे हार्दं स्वागतम्। सर्वे वयं भारतदेशे निवसामः। अस्मिन् देशे बहवः श्रेष्ठाः जनाः जन्म प्राप्तवन्तः, भारतमातुः सेवां कृतवन्तः च। ज्ञानिनः, विज्ञानिनः, राजानः, शास्त्रज्ञाः इत्यादयः बहवः अस्मिन् देशे जन्म प्राप्तवन्तः। एवमेव कवयः अपि देशेऽस्मिन् जन्म प्राप्य भारतदेशस्य कीर्तिं जगति सर्वत्र प्रसारितवन्तः। तादृशेषु श्रेष्ठकविषु अग्रगण्यः कविः भवति कालिदासः। एषः कालिदासः कविकुलगुरुः इति प्रख्यातः। सः महाकविः आसीत्। तस्य कालिदासस्य विषये अद्य किञ्चित् जानीमः। द्वितीयः पाठः, महाकविः कालिदासः। संस्कृतकविषु अग्रगण्यः कालिदासः कविकुलगुरुः, कविताकामिन्याः विलासः इति प्रसिद्धः अस्ति। आङ्ग्लसाहित्ये यथा शेक्स्पियर् प्रसिद्धः तथा कालिदासः भारतीयसाहित्यक्षेत्रे अनुपमः कविः, सर्वश्रेष्ठकविः इति गौरवं प्राप्तवान्। तस्य असाधारणप्रतिभां प्रदर्शयितुम् एकः श्लोकः प्रख्यातोऽस्ति। पुरा कवीनां गणना प्रसङ्गे कनिष्ठिकाधिष्ठित कालिदास, अद्यापि तत्तुल्यकवेरभावात् अनामिका सार्थवती बभूव। भारतदेशे बहवः विख्याताः कवयः जन्म प्राप्तवन्तः इति मया उक्तम्। तत्र संस्कृतकविषु अग्रगण्यः प्रप्रथमपङ्क्तौ तिष्ठति कालिदासः। संस्कृतकाव्यकर्तृषु प्रप्रथमः सः अद्वितीयः कविः अस्ति। सः कविकुलगुरुः इति प्रसिद्धः। कवीनां कुलं भवति, तस्य कुलस्य गुरुः एषः मार्गदर्शकः आसीत् सर्वेषां कवीनां कृते। कविताकामिन्याः विलासः इत्यपि एषः प्रसिद्धः। नाम कविताकन्यायाः कृते शोभावर्धकः आसीत् एषः। स्वीय कविताकामिनीनां शोभां सर्वत्र प्रदर्शितवान् अयं महाकविः कालिदासः। आङ्ग्लसाहित्ये शेक्स्पियर् इति प्रसिद्धः कविः आसीत्। तथा एव एषः कालिदासः अपि अतीव प्रसिद्धः। यद्यपि शेक्स्पियर् इति कवेः तुलना कालिदासेन भवेत्, यतः कालिदासः पूर्वमेव आसीत्, सः अतीव जगत्प्रसिद्धः आसीत्, अनन्तरमेव शेक्स्पियरः आगतवान् अस्ति। अथापि युष्माकं ज्ञानार्थं, यथा भवन्तः शेक्स्पियर् विषये बहु सम्यक् जानन्ति इति धिया एवं दत्तमस्ति। यथा शेक्स्पियर् प्रसिद्धः, प्रख्यातः, विख्यातः आसीत्, तथैव तेन प्रकारेण एव कालिदासः भारतीयसाहित्यक्षेत्रे अनुपमः कविः, श्रेष्ठकविः आसीत्। अस्माकं भारतीय साहित्यक्षेत्रेषु अद्वितीयः इति प्रसिद्धः आसीत् एषः कालिदासः। सः सर्वश्रेष्ठः कविः, सर्वेषु कविषु श्रेष्ठः आसीत्, अतीव श्रेष्ठः, अत्युन्नतस्थाने सः आसीत्। तथा सः गौरवं प्राप्तवान्, आदरम् अलभत। श्रेष्ठकविः, सर्वमान्यकविः इति सः प्रथां प्रसिद्धिं प्राप्तवान्, अलभत इति एतस्य अर्थः अत्र। तस्य असाधारणप्रतिभां प्रदर्शयितुम् एकः श्लोकः अत्र दत्तः अस्ति। तस्य अमितप्रतिभां प्रदर्शयितुं, द्योतयितुं कश्चन श्लोकः केनापि कविना रचितः वर्तते। सः श्लोकः अतीव प्रसिद्धः वर्तते। कालिदासस्य महिमानं, तस्य प्रख्यातिं वर्णयितुम् एषः श्लोकः रचितः अस्ति।
पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासः पूर्वं श्रेष्ठ कवीनां गणना समयः अभवत्। गणनावसरे गणनाकाले के श्रेष्ठाः कवयः सन्ति जगति इति कवीनां श्रेष्ठ कवीनां गणना कार्यम् आरब्धम्। यथा वयं गणना समये हस्ते विद्यमानाः अङ्गुलीः स्वीकृत्य गणनां कुर्मः, तथा गणनाकार्यम् आरब्धम्। तत्र कनिष्ठिका अङ्गुलीं वयं पुटीकृत्य कालिदासस्य नाम स्वीकृतवन्तः। कनिष्ठिका अङ्गुली कालिदासस्य नाम्नि स्थिता अस्ति। पुनश्च द्वितीयाम् अङ्गुलीं पुटीकर्तुं कालिदास सदृश कविः नासीत्। अतः द्वितीयायाम् अङ्गुल्यां कालिदासेन सदृशस्य कवेः नाम न आगतम् इति कारणेन तस्याः अङ्गुल्याः नाम अभवत् अनामिका। यत्र नाम एव नास्ति तादृशी अङ्गुली अनामिका इति। अधुनापि तस्याः अङ्गुल्याः नाम भवति अनामिका इत्येव। कनिष्ठिकायां कालिदासः आश्रितः आसीत्। पुनश्च अनामिका इति अङ्गुल्यां यस्य कस्यापि नाम न आगतम् इति कारणात् अद्यापि तत्तुल्यकवेरभावात्, न केवलं तस्मिन् समये, अद्यापि अस्मिन् काले अपि कालिदास सदृश कवेः नाम नास्ति इति कारणात् अनामिका इति या अङ्गुली अस्ति तस्याः नाम सार्थकम् अभवत्। पूर्वमेव तस्याः अङ्गुल्याः नाम अनामिका इति आसीत्, किन्तु कविः कश्चन स्वप्रतिभां प्रदर्शयितुं कालिदासस्य वर्णनां च कर्तुम् एवं कवितायाः रचना एवं श्लोकस्य रचनां कृतवान् अस्ति। बहु उत्तमः श्लोकः अयं कालिदासस्य महिमानं वर्णयति। अग्रे पश्यामः। यद्यपि कालिदासः प्रख्यातः तथापि तस्य देशकालादीनां विषये किञ्चिदपि न ज्ञायते। इदमस्माकं दौर्भाग्यम्। कालिदासः अस्माकं कविः इति भारतदेशस्य सर्वेषां जनपदानां जनाः वदन्ति। सः भारतदेशे सर्वत्र सञ्चारं कृत्वा उज्जयिन्यां दीर्घकालम् अवसत् इति ऊहा अस्ति। विक्रमनृपस्य आस्थाने नवमौक्तिकेषु अयं कालिदासः अन्यतमः इति अधोदत्तं पद्यं सूचयति। धन्वन्तरिक्षपणक अमरसिंह शङ्कु वेतालभट्टघटकर्पर कालिदासाः ख्यातो वराहमिहिरो नृपतेः सभायां रत्नानि वैवररुचिर्नवविक्रमस्य। अस्मिन् गद्यखण्डे किं विवरणं कृतम् इति पश्यामः। यद्यपि कालिदासः प्रख्यातः आसीत्, वयं जानीमः बहु प्रसिद्धः कविः एषः अस्ति, किन्तु संस्कृतकवीनाम् एषः महान् गुणः वर्तते। ते स्वीय प्रशंसां कदापि न कृतवन्तः। स्वीय देशकालादि विषये किमपि न उक्तवन्तः। तेषाम् उद्देश्यम् आसीत् केवलं काव्यद्वारा जनानां मनः आकर्षणं, जनानां ज्ञानवर्धनं, पुनश्च अस्माकं संस्कृतिं प्रति तेषां रुच्युत्पादनम् आसीत्। अतः एव ते काव्यानि रचितवन्तः, न तु तेषां नामानि प्रसारयितुम् अथवा तेषां नाम्नः प्रचारं कर्तुं तथा न कृतवन्तः। तेषां नाम्नां प्रचारं कर्तुं ते काव्यानि न रचितवन्तः। एवमेव वयं जानीमः कालिदासस्य देशकालादीनां विषये, तस्य स्थानविषये, तस्य समयविषये किञ्चिदपि स्पष्टता नास्ति, न ज्ञायते अस्माभिः। एतत् अधुनातनकालीनजनानां कृते दौर्भाग्यम् अस्ति। यतः अधुनातनकाले इतिहासकाराः केवलं तेषां देशकालादीनां विषये एव ज्ञातुम् इच्छन्ति, किन्तु अत्र अयं विचारः अस्ति, देशकालस्य विषये स्पष्टता नास्ति इति अस्माकं दौर्भाग्यस्य विचारः इति एतस्य पाठस्य लेखकः एवं चिन्तयति। किन्तु सौभाग्यस्य कारणम् एतदस्ति, अस्माकं भारतदेशस्य सर्वेषां जनपदानां जनाः वदन्ति
कालिदासः अस्माकं कविः, कालिदासः अस्माकं क्षेत्रे आसीत्, कालिदासः अस्माकं ग्रामे आसीत् इति ते साभिमानम् अभिमानपूर्वकं सगौरवं ते वदन्ति। एतत्तु अस्माकं सौभाग्यस्य कारणमस्ति। सः भारतदेशे सर्वत्र सञ्चारं कृत्वा, कः? कालिदासः भारतदेशे अस्माकं देशे सर्वत्र सञ्चारं कृतवान्। सर्वेषु क्षेत्रेषु सः अटनं कृत्वा तत्रत्य जनानां व्यवहारं ज्ञात्वा अत्यधिकान् विचारान् संगृह्य सः उत्तमानि काव्यानि अरचयत्। पुनश्च उज्जयिन्यां सः उज्जयिनी प्रदेशं सः बहु इष्टवान् इति ज्ञायते। तत्र बहुकालं सः स्थितवान् इति ऊहा अपि क्रियते। ऊहा वितर्कः एवं चिन्तनं क्रियते जनैः। विक्रमनृपस्य आस्थाने नवमौक्तिकेषु अयं कालिदासः अन्यतमः आसीत् इत्यपि ज्ञायते। नाम विक्रमार्कः इति कश्चन राजा आसीत्, सः अतीव प्रसिद्धः आसीत्। तस्य आस्थाने, तस्य सभायां नवरत्नानि आसन्। नवरत्नानि इत्युक्ते जातौ जातौ यदुत्कृष्टं तत् रत्नमित्यभिधीयते इति संस्कृते एकं वाक्यमस्ति। यस्यां कस्यां वा जातौ भवतु अतिश्रेष्ठं किमपि वस्तु अस्ति चेत् तद् वयं रत्नम् इति कथयामः। इदानीं कविषु कश्चन अत्यन्तं श्रेष्ठः वर्तते, सः कविरत्नम् इति कथ्यते। पुनश्च इदानीं पुस्तकेषु एकं पुस्तकमस्ति, तद् अतीव उत्कृष्टं पुस्तकमस्ति, पुस्तकरत्नम् इति वयं कथयामः। कन्यासु अतीव श्रेष्ठतमा काचित् भवति कन्या, तां वयं कन्यारत्नम् इति कथयामः। एवमेव नवरत्नेषु नवमौक्तिकेषु कालिदासः अन्यतमः आसीत् इति एकं पद्यं सूचयति। धन्वन्तरिः, क्षपणकः, अमरसिंहः, शङ्कुः, वेतालभट्टः, घटकर्परः, कालिदासः, पुनश्च वराहमिहिरः एवं नवप्रसिद्धाः पंडिताः, अत्युत्कृष्टाः पंडिताः विक्रमस्य आस्थाने पंडितेषु महाकविः कालिदासः अपि अन्यतमः आसीत्। सः सर्वश्रेष्ठ काव्यकर्ता इति गौरवं प्राप्तवान् आसीत्। धन्वन्तरिः, क्षपणकः, अमरसिंहः, शङ्कुभट्टः, वेतालभट्टः, घटकर्परः, कालिदासः, वराहमिहिरः, वररुचिः एवं नवरत्नानि विक्रमस्य आस्थाने प्रसिद्धपण्डितरूपेण आसन्। ते सर्वेपि विक्रमस्य सर्वासु समस्यासु परिहारं दत्त्वा विक्रमस्य ख्यातिं सर्वत्र प्रसारितवन्तः आसन्। परन्तु विक्रम नाम अनेके राजानः आसन्। अत्रापि कश्चन विचारः अस्ति, पश्यामः। विक्रमः नाम अनेके राजानः, महाराजाः आसन् भारतदेशे। अतः कालिदासेन वर्णितः विक्रमराजः कः, अस्य निर्धारणं दुष्करम् अस्ति। भारतदेशे बहवः विक्रमः इति नाम्ना प्रसिद्धाः आसन्। कदाचित् तेषां नामानि अपि तथा भवन्ति स्म। पुनश्च तेषां शौर्यं दृष्ट्वा एवं बिरुदम् अपि ते प्राप्तवन्तः आसन्, विक्रमः इति। राज्ञां श्रेष्ठत्वं प्रदर्शयितुमपि जनाः विक्रमः इत्यपि कथयन्ति स्म, वर्णयन्ति स्म। अतः कालिदासेन वर्णितः विक्रमराजः कः इति तत्र स्पष्टता नास्ति इति अत्र विचारः अस्ति। दुष्करं नाम कठिनम् इत्यर्थः, निर्धारणं नाम निश्चयः। कः विक्रमराजः इति निर्णयः कठिनविचारः इति अत्र निरूपितः अस्ति। कालिदासः विक्रमादित्यराजस्य आस्थानकविः इति बहुजनैः कथितम्। परं विद्वद्भिः कालिदासस्य कालस्य विषये अस्य कथनस्य विविधाः अभिप्रायाः अभिव्यक्ताः। सः क्रिस्तपूर्व प्रथमशतमाने क्रिस्तशक चतुर्थशतमाने वा अभवत् इति अभिप्रायः अस्ति। पश्यामः अत्र किमस्ति इति। कालिदासः विक्रमादित्यराजस्य आस्थानकविः इति बहवः चिन्तयन्ति, बहवः उक्तवन्तः। तत्रापि सर्वेपि पण्डिताः एनं विचारं नाङ्गीकुर्वन्ति। तेषां भिन्न भिन्न अभिप्रायाः सन्ति। कालिदासस्य कालविषये बहवः बहुविचारान् वदन्ति।
बहवः बहून् विचारान् वदन्ति, कथयन्ति, स्वीय अभिप्रायं प्रकटीकुर्वन्ति। अत्र बहवः अभिप्रायाः प्रकटीकृताः सन्ति। कालिदासः क्रिस्तशकात् पूर्वं प्रथमे शतमाने आसीत् इति केचन अभिप्रयन्ति, पुनश्च चतुर्थे शतमाने आसीत् इति केचन वदन्ति। एवं भिन्न भिन्न काले सः आसीत् इति अभिप्रायं प्रकटीकुर्वन्ति, स्पष्टता नास्ति इति अत्र निरूपितः। कालिदास विरचिताः 20-30 ग्रन्थाः उपलब्धाः, परन्तु तेषु केवलं 6-7 ग्रन्थाः एव कालिदासेन विरचिताः इति पण्डितैः पुष्टिताः। ते रघुवंशं, कुमारसम्भवम् इति 2 महाकाव्ये, मेघदूतः, ऋतुसंहारः इति 2 खण्डकाव्ये, मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलं च 3 नाटकानि। ऋतुसंहारस्य कर्तृत्वं प्रति सन्देहः अस्ति। विक्रमादित्यस्य सभायां कालिदासस्य नाटकानां मञ्चनं सञ्जातम्। कालिदास विरचिताः बहवः ग्रन्थाः उपलब्धाः, नाम अर्थात् कालिदास नाम्ना बहवः ग्रन्थाः उपलब्धाः सन्ति, किन्तु ते सर्वे कालिदासेन एव विरचिताः वा अथवा अन्ये कालिदास इति नाम्ना विरचितवन्तः इति न ज्ञायते। परन्तु किन्तु तेषु केवलं 6-7 ग्रन्थाः एव कालिदासेन विरचिताः इति बहवः पण्डिताः अभिप्रायं प्रकटयन्ति। कालिदासेन विरचिताः ग्रन्थाः प्रसिद्धाः के इत्युक्ते महाकाव्यद्वयमस्ति, रघुवंशं, कुमारसम्भवम् इति। रघोः वंशविषये रघुः, अजः, दिलीपः, दशरथः, रामः इत्यादीनां महाराजानां विषये कश्चन ग्रन्थः रचितः। सः ग्रन्थः रघुवंशम् इति नाम्ना प्रसिद्धः अस्ति। पुनश्च षण्मुखस्य कुमारस्य जननविषये ग्रन्थः रचितः, महाकाव्यं रचितं कुमारसम्भवमिति। एवं महाकाव्यद्वयं प्रसिद्धमस्ति। मेघदूतः, ऋतुसंहारः इति खण्डकाव्यद्वयमस्ति। केचन एव श्लोकाः सन्ति अत्र। मेघदूतः पुनः ऋतुसंहारः इति खण्डकाव्यद्वयमस्ति। 3 नाटकानि कालिदासेन रचितानि, तानि मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलम् इति। एतानि प्रसिद्धानि नाटकानि सन्ति। अत्र ऋतुसंहारस्य विषये तस्य लेखकस्य अथवा कर्तृत्वविषये संशयः अस्ति इति एतस्य पाठस्य लेखकः अभिप्रायं प्रकटीकरोति। तस्य कालिदासस्य ग्रन्थाः बहु प्रसिद्धाः भवन्ति स्म। अतः विक्रमराजस्य आस्थाने कालिदासस्य ग्रन्थानाम् अथवा नाटकानां विषये चर्चा भवति स्म। तस्य नाटकानां प्रदर्शनमपि भवति स्म इति एतस्य वाक्यस्य अर्थः। विक्रमादित्यस्य सभायां कालिदासस्य नाटकानां मञ्चनं, प्रदर्शनम् अथवा तस्य विषये चर्चा अपि भवति स्म। कालिदासस्य कृतिषु प्रसादमाधुर्यगुणयोः अपूर्वं सम्मिश्रणं वर्तते। रसपरिपाकोऽपि उत्तमरीत्या भवति। कालिदासः नीरसं कथानकमपि सरसं मनोरमं च करोति। कालिदासस्य कविता विषये किं वैशिष्ट्यं भवति तत्र तस्य कालिदासस्य ग्रन्थेषु, कृतिषु इति विचारे अत्र किञ्चित् निरूपितमस्ति। कालिदासस्य कृतिषु प्रसादमाधुर्यगुणयोः सम्मिश्रणं भवति। प्रसादः इति काव्यगुणः कश्चन अस्ति, पुनश्च माधुर्यम् इति कश्चन गुणविशेषः अस्ति। तयोः गुणयोः सम्मिश्रणं, मेलनं भवति कालिदासस्य कृतिषु। कालिदासस्य कृतयः अतीव मनोरञ्जकाः भवन्ति, सन्तोषं जनयन्ति, माधुर्यमपि उत्पादयन्ति। अतः प्रसादस्य, माधुर्यस्य एवं गुणयोः सम्मिश्रणं तत्र वर्तते। रसपरिपाकः अपि भवति, नाम कालिदासः सः शृङ्गारकविः, शृङ्गाररसं विशेषतः सः प्रकटीकरोति। स्वीयकृतिषु शृङ्गाररसस्य शोभां प्रदर्शयति। अतः तस्य परिपाकः, काव्यरसस्य परिपाकं, परिपक्वतां वयं कालिदासस्य कृतिषु द्रष्टुं शक्नुमः। सः नीरसं कथानकमपि, या कापि वा कथा भवतु,
कथायाः स्वारस्यं सम्यक् नास्ति चेदपि कालिदासः स्वीय प्रतिभाम् उपयुज्य नीरसं काव्यमपि सः सरसं करोति, अथवा यत्र रसहीना कापि कथा भवति तामपि कथां सः अतीव रसवत्तरां करोति। तादृशः निपुणः आसीत् सः। कालिदासस्य लोकप्रियतायाः कारणं तस्य ललिता परिष्कृता शैली अस्ति। अलङ्कारेषु उपमायाः प्रयोगः अद्वितीयः अस्ति। चरित्रचित्रणे कालिदासः अतीव पटुः अस्ति। भाषा भावश्च पात्रानुकूलौ तिष्ठतः। कालिदासस्य प्रकृतिचित्रणम् अतीव रम्यम् अस्ति। कालिदासस्य उपमा प्रयोगः अनुपमोऽस्ति। कथ्यते अपि उपमा कालिदासस्य। प्रसिद्धा उक्तिरस्ति उपमा कालिदासस्य इति। तद्विषये अस्मिन् गद्यखण्डे लिखितमस्ति। कालिदासस्य जनप्रियतायाः कारणमस्ति तस्य लेखनशैली, तस्य ललिता शैली, अतीव सरला शैली अस्ति। पुनश्च अतीव परिपक्वता अस्ति तस्य लेखनकौशल्ये। कालिदासस्य काचित् लेखना शैली वर्तते, कश्चन लेखनक्रमः वर्तते, सः बहु सरलः वर्तते। अलङ्काराः, उपमादयः, उपमारूपकादयः अलङ्काराः ये भवन्ति तेषाम् अलङ्काराणाम् उपयोगे कालिदासः सिद्धहस्तः आसीत्। सः अद्वितीयः अस्ति। उपमाम् उपयुज्य सः काव्यस्य विवरणं बहु सम्यक् करोति। न केवलं तत्, चरित्रचित्रणे अपि कालिदासः अतीव पटुः अस्ति। यस्य कस्यापि चरित्रम्, इतिहासं प्रदर्शयितुं सः अतीव प्रतिभावान् अस्ति। यथा रघूणां वंशस्य चारित्र्यं बहु सम्यक् सः चित्रितवान्। तादृशः चतुरः सः कालिदासः। भाषा भावश्च पात्रानुकूलौ तिष्ठतः। यथा नाटकेषु पात्राणि भवन्ति, पात्रानुसारं सः तेषां भाषामपि परिवर्तयति। यथा उच्चपात्रं भवति महाराजः, महाराज्ञी, मन्त्री इत्यादीनां पात्राणि सः बहु सम्यक् उत्तमभाषया सः पूरयति। तथैव कश्चन सेवकः, दूतः इत्यादयः भवन्ति, तेषां पात्रचित्रणे सः अन्यां भाषाम् एव उपयुज्य काव्यविवरणं करोति। न केवलम् एतत्, कालिदासः निसर्गस्य, प्रकृतेः, परिसरस्य चित्रणे, विवरणे, वर्णनकलायाम् अतीव चतुरः पटुः आसीत्। तस्य काव्यानि यदि वयं पठामः तदा प्रकृतिसौन्दर्यं कथं सः वर्णितवान् इति सम्यक् ज्ञायते। अतः सः प्रकृतिचित्रणेऽपि अतीव चतुरः आसीत्। पुनश्च उपमाप्रयोगे अद्वितीयः अस्ति सः। यथा कालिदासः अलङ्कारेषु उपमाप्रयोगम् उपयुज्य काव्यविवरणं कृतवान्, काव्यानि रचितवान्, तथा अन्ये कवयः उपमाम् उपयुज्य काव्यानि न अरचयन्। अतः एषः उपमा कालिदासस्य इति उक्त्या एव प्रसिद्धः अस्ति। तथा बहु सम्यक् उपमालङ्कारम् उपयुज्य स्वीयकाव्यानि अरचयत्। सत्यमस्ति इदं वचनम् उपमा कालिदासस्य। छात्राः, एषः अतीव श्रेष्ठः कविः, अद्वितीयः कविः, अस्माकं भारतीयः कविः, संस्कृतस्य कविः इति अस्माकम् अभिमानास्पदः विचारः अस्ति। अतः भो प्रियाः छात्राः, भवन्तः अपि यथा अवसरं लभ्यते तथा कालिदासस्य कृतीनाम् अध्ययनं पठनं कुर्वन्तु। तत्र प्रतिभायाः स्वरूपं ज्ञातुं शक्यते। यदि वयं कालिदाससदृशादीनां कवीनां, तत्रापि संस्कृतकवीनां संस्कृतकाव्यानि पठामः तदा अस्माकं भारतीयानां प्रतिभाशक्तिः कियती आसीत् इति वयं ज्ञातुं शक्नुमः। धन्यवादः।